हरे ओम स्वस्ति न इंद्रो बृहस्रवाः स्वस्ति न पोषा विश्ववेदाः स्वस्ति नस्तारक्षो आरिष्टनेमे स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पयः ओघधेनुपयो दिव्यन्तरिक्षे पयो धाः पयस्वतेः प्रदिशः सन्तु मह्यम् ॐ विष्णोररागमसि विष्णोः श्रोत्रेस्थो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्व ॐ मह्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता जित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ चत्वारि शृङ्गात्रयो अस्य पाद द्वे शीरेखे सप्त हस्तासो अस्य त्रिधा बद्धो वृखभोरोरवेति महो देवो मर्त्यान् आविवेश नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अदितिर्जौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितेः पञ्च जना अदितिर्जातमदितिर्जनित्वम् दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्वाय सहसा अथो जीव शरदः शतम् यौ शान्तिरन्तरिक्षो शान्तिः पृथिवी शान्तिरापः शान्तिरौखदयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वद्भो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ शान्तिः शान्तिः शान्तिः।